अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् आयोज्यमाने नवकार महामन्त्र दिवस कार्यक्रमे उपस्थितः स्यात्। जगते प्रदद्यात् शान्ति अहिंसा सन्देशम् असौ। आध्यात्मिक सद्भाव नैतिक चेतनायाः एकः महत्वपूर्णः अस्ति उत्सवः एषः। प्रधानमन्त्री नरेन्द्र मोदी राइजिंग भारत समिट इति शिखर सम्मेलनं सम्बोधितवान्। अथ वेव प्लेटफॉर्म इत्येतस्य मञ्चस्य उल्लेखं कृतवान्। उक्तवान् यत् भारतीय कलाकाराः भविष्यन्ति प्रोत्साहिताः। तावत् विषयवस्तु वैश्विक स्तरे प्रापयितुं करिष्यति कार्यम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः विदेशयात्रायाः द्वितीये दिने स्लोवाकिया देशं प्राप्तवती। अद्य स्लोवाकिया देशस्य राष्ट्रपतिं पीटर पेलेग्रिनी इत्येतम् अथ अन्यैः प्रमुखराजनेतृभिः च समं कुर्यात् मेलनम्। ब्रिटेन देशस्य यात्रायाम् अस्ति वित्तमन्त्रिपदासीना निर्मला सीतारमणः। अद्य ब्रिटेन देशस्य वित्तमन्त्रिणा समं कुर्यात्। भारत ब्रिटेन आर्थिक वित्तीय वार्तायाः सः अध्यक्षताम्। अन्ते तावत् देशे प्रवर्तितः नवः वक्फ विधिः सम्बद्धानि नव प्रावधानानि अपि प्रवर्तितानि। पश्चिम बंगालस्य मुर्शिदाबाद स्थले विधिविरोधे हिंसाचारः। एप्रिल मासस्य 10 दिनाङ्कं यावत् अन्तर्जाल सेवा पिनद्धा। धारा 63% प्रवर्तिता। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः प्रायः 8 वादने नवदिल्लीस्थिते विज्ञानभवने आयोज्यमाने नमोकार महामन्त्र इति दिवसकार्यक्रमे सम्मिलितः भवेत्। अत्रावसरे प्रधानमन्त्री तत्र उपस्थितं जनसमूहमपि सम्बोधयेत्। अवधेयं यत् नमोकार महामन्त्र दिवसः आध्यात्मिक सद्भाव नैतिक चेतनायाः एकः महत्वपूर्णः उत्सवः अस्ति। एषः उत्सवः जैन धर्मे सर्वाधिकः पूजनीयः अस्ति। अथ सार्वभौमिक मन्त्रस्य नमोकार महामन्त्रस्य सामूहिक जापेन जनान् एकीकरोति। एषः दिवसः सर्वान् अपि आत्मशुद्ध्यर्थं सहिष्णुतायै सामूहिक कल्याणार्थं च सन्ततं प्रोत्साहितान् करोति। एतस्मिन् अवसरे 8,100 देशानां जनाः शान्त्यर्थं परस्परं सौहार्दार्थं च समवेताः स्युः। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी गतदिने नवदिल्ल्यां राइजिंग भारत समिट इति सम्मेलनं सम्बोधितवान्। तत्र कला संस्कृत्योः प्रोत्साहनार्थं वेव्स इति अन्तर्जालपटलम् असौ प्रशस्तवान्। प्रधानमन्त्रिणा एतस्मिन् अवसरे कथितं यत् अग्रिमे मासे मुम्बई महानगरे एतत् सम्बद्धं विशेषायोजनं स्यात्। तत्रैव असौ उक्तवान् यत् एतदर्थं महती व्यवस्था क्रियमाणा अस्ति। एतेन हि भारतीय कलाकाराः नितरां प्रोत्साहिताः स्युः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या द्विदिवसीय यात्रायाः पोर्टुगल देशस्य यात्रायाः अनन्तरं स्लोवाकिया देशं सम्प्राप्ता अस्ति। राष्ट्रपतिवर्या दिनद्वयं यावत् अर्थात् अद्य श्वः च स्लोवाकिया देशे अस्ति। एतस्मिन् यात्राक्रमे द्रौपदी मुर्मुवर्या स्लोवाकिया देशस्य राष्ट्रपतिं पीटर पेलेग्रिनी इत्येतम् अथ प्रधानमन्त्रिणं रॉबर्ट फिको इत्येतं च सम्मिल्य द्विपक्षीयोपवेशनानि अपि समाचरेत्। इतः पूर्वं पोर्टुगल देशे यात्रायाः अन्तिमे दिने राष्ट्रपतिवर्या लिस्बन इत्यत्र महात्मा गान्धेः कस्तूरबा गान्धेः च प्रतिमयोः पुष्पाञ्जलिं समार्पयत्। ततः च राष्ट्रपतिवर्या राधाकृष्णमन्दिरे पूजामपि अकरोत्। तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या पोर्टुगल प्रधानमन्त्रिणं लुईस मोंटेनेग्रो इत्येतं मिलितवती। उभाभ्यां नेतृभ्यां तावत् द्विपक्षीय सम्बन्धानां दृढीकरणार्थं चर्चा विहिता। अथ च व्यापार वाणिज्य रक्षा विज्ञान प्रविधीः समेत्य ऊर्जा सदृशेषु क्षेत्रेषु परस्परं सहयोगावसराः सन्ति इत्येतस्मिन् विषये नेत्रोः सहमतिः सञ्जाता।
तत्रैव राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या चम्पालिमॉड फाउण्डेशन् इत्यस्य प्रतिष्ठानविशेषस्य यात्रामपि कृतवती। चम्पालिमॉड प्रतिष्ठानं नैजं जैवचिकित्सकीयानुसन्धानप्रतिष्ठानम् अस्ति, यत्र भारतीयछात्राः शोधार्थं गच्छन्ति। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भारतीयशोधकर्तृभिः सह अमिलत् अथ तैः सह संवादमपि अकरोत्। इतः पूर्वं च राष्ट्रपतिवर्या पोर्टुगल देशस्य संसदः अपि गतवती। अत्रावधौ पोर्टुगल संसदः अध्यक्षः राष्ट्रपति मुर्मुवर्यां तत्रत्यां संसदीय प्रक्रियां विवृतवान्। उभयोः मिथः विभिन्नेषु द्विपक्षीयेषु अन्ताराष्ट्रिय प्रकरणेषु च चर्चा सञ्जाता। तावत् पोर्टुगाल देशस्य यात्रायाः अन्तिमे दिने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः पोर्टुगल देशे निवसन्तं भारतीयं समुदायं सम्बोधितवती। अत्रान्तरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कथितं यत् भवन्तः पोर्टुगल देशे भारतस्य बहुलतावादी संस्कृतेः प्रतिनिधित्वं कुर्वन्तः सन्ति। वस्तुतः तु भवन्तः भारतस्य राजदूताः एव सन्ति। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः पोर्टुगल यात्रा विषये विदेशमन्त्रालयीयः पश्चिमक्षेत्रसचिवः तन्मयलालः संसूचितवान् यत् राष्ट्रपतिवर्यायाः यात्रावधौ पोर्टुगल देशेन UNSC इत्युक्ते संयुक्तराष्ट्रसुरक्षापरिषदि भारतस्य स्थायी सदस्यता विषये समर्थनं ख्यापितम्। राष्ट्रपतिवर्यया च एतदर्थं पोर्टुगल देशस्य नेतृत्वम् आलक्ष्य कृतज्ञता अभिव्यक्ता। ब्रिटेन देशस्य यात्रामुद्दिश्य गता वित्तमन्त्रिपदासीना निर्मला सीतारमणः गतदिने इंडिया हाउस इत्यत्र आयोजितं कार्यक्रमं सम्बोधितवती। अत्रावसरे वित्तमन्त्रिणा कथितं यत् गते दशके आधारभूतसंरचनायाः विकासः अस्माकं नीतिगतायाः प्रतिबद्धतायाः आधारः अवर्तत। पश्चिम बंगाल राज्ये वक्फ संशोधन विधेयकस्य विरोधे मुर्शिदाबाद नगरस्थे जंगीपुरे हिंसाचरणं सञ्जातम्। अत्रान्तरे उपद्रविणः अनेकानि आरक्षिविभागीय वाहनानि ज्वालितवन्तः। प्रदर्शनकारिणः तत्र पाषाणखण्डान् अपि क्षिप्तवन्तः। पश्चिम बंगाल राज्यस्य मुर्शिदाबादं तादृशं क्षेत्रमस्ति यत्र प्रतिशतं 66 मताः इस्लाम मतावलम्बिनः सन्ति। तस्मात् वक्फ संशोधन विधेयकस्य सर्वाधिकः विरोधः तत्र जायमानः अस्ति। सेतो मच्छिन्द्रनाथ रथयात्रा काठमाण्डू नगरे समाचरिता, यत्र सेतो मच्छिन्द्रनाथस्य प्रतिमायाः संवाहकं काष्ठनिर्मितरथं 5 दिनानि यावत् काठमाण्डू नगरस्य विभिन्नेषु स्थानेषु प्रापितं गतम्। अवधेयं यत् सेतो मच्छिन्द्रनाथः काठमाण्डू नगरे हिन्दुधर्मावलम्बिभिः बौद्धधर्मावलम्बिभिश्च पूजनीयः वर्षादेवतात्वेन अस्ति। नेपाल देशे चैत्रमासे काठमाण्डू नगरवासिनः सेतो मच्छिन्द्रनाथ यात्रां समाचरन्ति। अत्रावसरे भक्ताः पारम्परिकवेशभूषामपि धारयन्ति। भगवतः महावीर जन्म कल्याणक दिवसस्य पावने अवसरे गतदिने मुम्बई महानगरस्य प्रभादेवी स्थिते रवीन्द्रनाट्य मन्दिरे अन्तः धार्मिक संवादद्वारा विश्वशान्ति सद्भावना इति विषये एका राष्ट्रिया संगोष्ठी समायोजिता। लोकमत मीडिया ग्रुप इत्येतस्य अथ अहिंसा विश्वभारती संस्थायाः संयुक्ते तत्त्वावधाने आयोजिते एतस्मिन् सम्मेलने महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् इत्येषः, बिहारराज्यस्य राज्यपालः डॉक्टर आरिफ मोहम्मद खान इत्येषः च मुख्यातिथित्वेन उपस्थितौ आस्ताम्। तावत् जैनाचार्यः लोकेशः, महाराष्ट्रस्य मन्त्री श्री मंगलप्रभात लोढा इत्येषः, बौद्ध भिक्षुः भदन्त राहुल बौद्धिः अथ अन्ये अपि गणमान्याः संगोष्ठीं सम्बोधितवन्तः। कार्यक्रमं सम्बोधयन् महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् इत्येषः उक्तवान् यत् भगवतः महावीरस्य दर्शनाश्रयणेन विश्वे शान्तिः सद्भावना इति द्वयमपि सम्भवम्। तत्रैव बिहारस्य राज्यपालः डॉक्टर आरिफ मोहम्मद खान इत्येषः कथितवान् यत् भगवतः महावीरस्य अनेकान्तदर्शनेन युद्ध हिंसा सहितानाम् अनेकेषां वैश्विकसमस्यानां समाधानं सम्भवम् अस्ति। तावत् वैश्विक शांति सद्भावनायै अन्तः धार्मिक संवादः आवश्यकः इति उक्तवान् विश्वशान्तिदूतः आचार्यः लोकेशः।
एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।